हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः सिंहाय च पतपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अंत्रे च नीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आचार्याय च लाज्याय च नमः शिष्याय च पेन्याय च नमः सिकत्याय च प्रवाक्याय च नमः हिरण्याय च प्रपद्याय च नमः किकुंशिलाय च क्षेनाय च नमः कपद्दिने च उक्तकुलस्तके च नमो गोष्ट्याय च गुह्याय च नमस्तल्प्याय च गेह्याय च नमो नमः काट्याय च कक्वरेष्टाय च नमो उदय्याय च निवेष्ट्याय च नमः पागुंधव्याय च रजस्याय च नमः शुष्क्याय च रित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्म्याय च दूर्म्याय च नमो पर्ण्याय च वर्णसिद्ध्याय च नमो पक्रमाणाय च विज्ञते च नमो आक्यते च पक्यते च नमो वक्किरिकेभ्यो देवानागुतजेभ्यो नमो क्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः अनिरतेभ्यो नमो आमीवत्केभ्यः रुद्रस्य भेषजे तया नो मृडजीवसे इमागं रुद्राय तपसे कपद्दिने क्षेद्वीराय प्रभरामहेवतिं यदानतिपते चतुष्पते विश्वं पुष्टं ग्रामे अस्मिन् अनातरम् उडानो रुद्रतो मयस्कृति क्षेद्वीराय नवसा विधेमते यच्छन्त योश्च मनुराय जयपितश्चामुद्रप्रणीतो मानो महान्तमुतमानो अर्पकं मानो क्षन्तमुतमानुक्षितं मानो विदयीपितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिजः मानस्तोके तनये मान आयुष्मानो गोषुमानो अश्वेशरीरिजः वीरान्मानो रुद्रभामितो वदीर्ह विश्वन्तरु नमसा विधेमते आरात्ते गोग्नौतपूरुषग्ने क्षेद्वीराय सुम्नमस्मेते अस्तो रक्षातनादिदेव प्रोक्षदाच्चरश्चद्वीर्षा सुविस्वगस्तगप्रदं युवानुगं युगन्नविमुक्तवद्रुग्नो उडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन् युवन्तसेना परिणो रुद्रस्येतरुणक्स्पर्शेतस्य दुर्मतिरघायो अवस्थिरामगड्बीड्वस्तोकाय तनजाय मुडया वीडुष्टमशिवतमशिवस्वनो भव परमे वृक्षायुधं निधाय कृत्तिं वसान आचरविमाकं बिभ्रदागहि विकिरे विलोहित नमस्ते अस्तु भगवः यास्ते शास्त्रकम् एतमन्यन्तता शास्त्राणि शास्त्रदा बाहोस्तव हेतयः तासामीशानो भगवत्पराचीनामुखाकृति शास्त्राणि रुद्रो अधिभूम्यां तेषागं शास्त्रयोधने वदन्वानि धन्वसे अस्मिन् अन्तरिक्षे भवादि नीलग्रीवाशितिकण्ठादक्षमातरा नीलग्रीवाशितिकण्ठादिवगं रुद्रा उपस्थिता ये वृक्षेस्तस्मिन् नीलग्रीवो विलोहितः ये भूतानामधिपतयो विशिखाकपद्दिनः ये अन्येषु विद्यन्ति पात्रेषु युतो जनान् ये पदां वैरक्षैले उदायुधः ये तीर्थान् प्रचरन्ति सुखावन्तो निषङ्गिनः एतावन्तश्च पूजागन्तश्च दिशो रुद्रो वितस्तरे तेषागं रास्त्रयोधने वदन्वाय धन्वसे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे दिविषामन्नं वातो वर्षस्तेभ्यो दश प्राचीर्दश दक्षिणादश दचीर्चीर्दशस्तीर्दशस्तेभ्यो नमस्ते नो मुडयन्ततो दिष्टोदस्तुतं वो ज्येष्ठितं वो जम्बे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनो उर्वारुकैवन्दनान्मुच्योर्मुक्ष्यमामृतातो यो रुद्रो अग्नौ यो अप्सो ओषधीशो रुद्रो विश्वाभुवनानि वेच तस्मै नमोऽस्तु एतेदात्रमयितं पाशा मृत्यो मर्चाय हन्तवे तान्यज्ञस्य मायजा सर्वानमजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरद्रोमाभिशान्तकः तेनान्येन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवोम् सोमायुगं श्रीपुरुषं जगतो शिवेन वचतार्त्वा गिरिशाश्च वदामते यदा नः सर्वमिज्जगदेक्षुकं रमनाथतो अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिषेक अहीकृत्य सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुणोत बभ्रुस्वमङ्गलः ये चेमागं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशाखम् एडय्यमहे असव्यो सर्पति नीलग्रीवो विलोहितः उतैनं गोपादर्शन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृजातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो याश्चत्वानोहन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तुपयो रात्रियोज्ञां याश्च ते अस्तैषवः पराता भगवो वा अवतत्यदनुस्तकं राष्ट्राक्षसते तते निशीर्यशल्यानां मुखा शिवो नः सुमना भव विद्यन्दनुःकपर्दिनो विशल्यो बाणवागमुत अनेशन्नस्येषव आवरस्य निषङ्गतिः जाते हेतुर्वीडुष्टमस्ते बभूव ते धनुः तयास्मान् विश्वतसमयक्ष्मया परिभुजा
नमस्ते अस्तवायुधाय नातताय दृष्णवे उभाभ्यां तते नमो बाहुभ्यां तव तन्मने परिते तन्मनो हेतिरस्मान् उणक्तु विश्वतः अतो यैषदिस्तवारे अस्मन्निदेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय तुषीमते पथीनां पतये नमो नमो बब्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमः सूताय हन्त्याय यवनानां पतये नमो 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 रोहितायस्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो भुवन्तये वारिवृक्षौषधीनां पतये नम उच्चैर्घोषाय क्रन्दयते पर्थीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुवाय निषङ्गिने स्थेनानां पतये नमो नमो निषङ्गिण इषदिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचयारण्यानां पतये नमो नमः सुगागिभ्यो जिगागं सद्यो उष्णतां पतये नमो नमः शिवद्यो नक्तन्तिरभ्यप्रकृन्तानां पतये नमो उष्णीजने गिरिचराय कुलुञ्चानां पतये नमो नमः विषुमद्भ्यो तन्वाविभ्यश्च वो नमः आतन्वानेभ्यः प्रतिदानेभ्यश्च वो नमो नमो आयत्सभ्यो विशुद्धभ्यश्च वो नमः सभ्यो विद्युभ्यश्च वो नमः आसीनेभ्यश्च जानेभ्यश्च वो नमो नमः सभज्यो जाग्रभ्यश्च वो नमो नमः नमस्तिष्ठभ्यो दाव्रभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम आव्यादिनीभ्यो विविद्यन्तेभ्यश्च वो नमः उगनाभ्यश्च गुंहतेभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो मध्यक्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यो संग्रहितभ्यश्च वो नमो नमः सक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुन्दिष्टेभ्यो निषादेभ्यश्च वो नमो नमो ईशुज्योदन्नकुभ्यश्च वो नमो नमो मृगयुभ्यस्तनिभ्यश्च वो नमो अश्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय तरुत्राय नमः शर्वाय तपतपतये नमो नीलग्रीवाय दिकण्ठाय नमो नमः कपर्दिने युक्तकेशाय नमः सहस्राक्षाय सतन्मने नमो गिरिशाय विष्टाय नमो नीडुष्टमाय चमते नमो रस्वाय वामनाय नमो ब्रोते वर्षीयते नमो वृत्ताय समृद्धने नमो आशवे चाजिराय नमः शीघ्राय च शीभ्याय नमः ऊर्म्याय च सन्याय नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो गुरुवर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः शिवाय च प्रतिश्रिवाय च नमः आश्रितेनाय च सुरजाय च नमः शूराय च वविन्दते च नमो वर्मिने च वरोदिने च नमो बिल्मिने च कवचने च नमः श्रुताय सुतेनाय च नमो दुन्दुभ्याय च सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमो भवे भवेनादि भवे भवस्समान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमो कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तरुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवो ओम् प्रियंच मे मयच्च मे प्रियंच मे कामश्च मे कामश्च मे रमणश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे चश्च मे भगच्च मे द्रविणञ्च मे इन्द्राच मे दत्ताच मे रोच्च मे प्रसोच्च मे धीरञ्च मलयञ्च मे नामयुच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सूचा च मे सुदिनञ्च मे श्रीपार्वती राजराजेश्वर स्वामी देवताभ्यो नमः।
अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। पुष्टिवर्धनौ उर्वारुकैवन्दनान् मृत्योर्मुक्षमामृतातो यो रुद्रो अग्नौ यो अप्सो ओषधीशो रुद्रो विश्वभुवनानि वेद तस्मै नमोऽस्तु। एते दास्त्रमहितं पाशा मृत्यो मृत्याय हन्तवेदान्यज्ञस्य मायदा सर्वानवजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरुद्रो माविशान्तका तेनान्येन आप्यस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवम्। नाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणं त्रिशाकैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि। एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणं सालग्रामेषु विप्रेषु तटाके वनकूपयो यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पणं दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एकबिल्वं शिवार्पणम् एकञ्च बिल्वपत्रैश्च कोटियज्ञफलं लभेत् महादैवतैश्च पूजार्थम् एकबिल्वं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदाय नमः। नानाविधा परिमलपत्रिपुष्पाणि समर्पयामि पुष्पैः पूजयामि। बुद्धिविनाशाय दीपज्योतिर्नमोऽस्तु ते। दीपं ज्योति परब्रह्म दीपं ज्योति जनार्दन दीपेन हरतु मे पापं संध्यादीपं नमोऽस्तु ते। श्री पार्वती राजराजेश्वर स्वामिने नमः। नारिकेलदीपं समर्पयामि।